अथ 45 सर्गः। वीक्षमाणस्ततो लङ्काम् कविः कृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। किम् नु खल्ववशिष्टम् मे कर्तव्यमिह साम्प्रतम् यदेषाम् रक्षसाम् भूयः सन्तापजननम् भवेत्। वनम् तावत् प्रमथितम् प्रकृष्टा राक्षसा हताः बलैकदेशः क्षपितः शेषम् दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलः श्रमः। यो ह्ययम् मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणम् न्याय्यम् कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलः स विद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहाद्गृहम् राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निम् तत्र विनिक्षिप्य श्वसनेन समो बली। ततोऽन्यत्पुप्लुवेवेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निम् कालानलशिखोपमम्। वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूथपः जम्बुमालेः सुमालेश्च ददाह भवनम् ततः। रश्मिकेतोश्च भवनम् सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च कराळस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनम् मकराक्षस्य चैव हि नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः। यज्ञशत्रोश्च भवनम् ब्रह्मशत्रोस्तथैव च वर्जयित्वा महातेजा विभीषणगृहम् प्रति क्रममाणः क्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेष्वृद्धिमतामृद्धिम् ददाह कपिकुञ्जरः। सर्वेषाम् समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे नानामङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम्। ननाद हनुमान् वीरो युगान्तजलदो यथा श्वसनेन च संयोगादतिवेगो महाबलः। कालाग्निरिव जज्वाल प्रावर्धत हुताशनः प्रदीप्तमग्निम् पवनस्तेषु वेश्मसु चारयन्। तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि व्यशीर्यन्तरत्नवन्ति महान्ति च। तानि भग्नविमानानि निपेतुर्वसुधातले भवनानीव सिद्धानामम्बरात् पुण्यसंक्षये। सञ्जज्ञेतुमुलः शब्दो राक्षसानाम् प्रधावताम् स्वे स्वे गृहपरित्राणे भग्नोत्साहोज्झितः श्रियाम्। नूनमेषोऽग्निरायातः कपिरूपेण हा इति क्रन्दन्त्यः सहसापेतुस्तनम् धयधरा स्त्रियः। काश्चिदग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामन्य इवाम्बरात्। वज्रविद्रुमवैदूर्यमुक्ता रजतसंहतान् विचित्रान् भवनाद्धातून् स्यन्दमानान् ददर्शसः। नाग्निस्तृप्यति काष्ठानाम् तृणानाम् च यथा तथा हनूमान् राक्षसेन्द्राणाम् वधे किञ्चिन्न तृप्यति। न हनूमद्विषस्तानाम् राक्षसानाम् वसुन्धरा हनूमता वेगवता वानरेण महात्मना। लङ्कापुरम् प्रदग्धम् तद्रुद्रेण त्रिपुरम् यथा
ततः स लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयम् प्रदीप्तो हनूमता वेगवतोपसृष्टः युगान्तकालानलतुल्यरूपः समारुतोऽग्निर्ववृधे दिवस्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षः शरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशः सुतेजालङ्काम् समस्ताम् परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैर्भिन्दन्निवाण्डम् प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रूक्षप्रभक्यम् शुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो निलो वा रौद्रोऽग्निरर्कोधरदश्च सोमो न वानरोऽयम् स्वयमेव कालः किम् ब्रह्मणः सर्वपितामहस्य लोकस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किम् वैष्णवम् वा कपिरूपमेत्य रक्षो विनाशाय परम् सुतेजः अचिन्त्यमव्यक्तमनन्तमेकम् स्वमायया साम्प्रतमागतम् वा इत्येवमूचुर्बहवो विशिष्टा रक्षोगणास्तत्र समेत्य सर्वे सप्राणिसङ्घाम् सगृहाम् सवृक्षाम् दग्धाम् पुरीम् ताम् सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा साश्वरथा सनागा सपक्षिसङ्घा समृगा सवृक्षारुरोददीनातु मुलम् सशब्दम् हातातः पुत्रककान्तमित्रः जीवितेषाङ्गहतम् सुपुण्यम् रक्षोभिरेवम् बहुधा ब्रुवद्भिः शब्दः कृतो घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूता बभूव शापोपहतेव लङ्का ससम्भ्रमम् त्रस्तविषण्ण राक्षसाम् समुज्ज्वलज्वालहुताशनाङ्किताम् ददर्श लङ्काम् हनुमान् महामना स्वयम्भुरोषोपहतामिवावनिम् भङ्क्त्वा वनम् पादपरत्नसङ्कुलम् हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीम् ताम् ग्रहरत्नमालिनीम् तस्थौ हनूमान् पवनात्मजः कपिः स राक्षसांस्तान् सुबहूंश्च हत्वा वनम् च भङ्क्त्वा बहुपादपम् तत् विसृज्य रक्षो भवनेषु चाग्निम् जगाम रामम् मनसा महात्मा ततस्तु तम् वानरवीरमुख्यम् महाबलम् मारुततुल्यवेगम् महामतिम् वायुसुतम् वरिष्ठम् प्रतुष्टुवुर्देवगणाश्च सर्वे देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरपन्नगाश्च भूतानि सर्वाणि महान्ति तत्र जग्मुः पराम् प्रीतिमतुल्यरूपाम् भङ्क्त्वा वनम् महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीम् भीमाम् रराज स महाकपिः गृहाग्र्यशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवार्चिमाली लङ्काम् समस्ताम् सम्पीड्य लाङ्गूलाग्निम् महाकपिः निर्वापयामास तदा समुद्रे हरिपुङ्गवः ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्काम् प्रदग्धाम् ताम् विस्मयम् परमम् गताः तम् दृष्ट्वा वानरश्रेष्ठम् हनूमन्तम् महाकपिम् कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 54 सर्गः।